श्रीगुरुभ्यो नमः। हरिः ॐ। गणानां त्वा गणपतिगुं भवामहे कविं कवीनामुपमश्रवस्तमम् ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पत आनः शृण्वन्नोतिभिः श्रीदसादनम्। श्रीविघ्नेश्वराय नमः। ॐ प्रणो देवी सरस्वती वाजेभिर्वाजिनीवती धेनाववित्र्यवतु। श्री सरस्वत्यै नमः। ॐ सुमुखश्चैकदन्तश्च कपिलो गजकर्णकः लम्बोदरश्च विकटो विघ्नराजो गणाधिपः धूम्रकेतुर्गणाध्यक्षः पालचन्द्रो गजाननः। द्वादशैतानि नामानि यः पठेत् शृणुयादपि विद्यारम्भे विवाहे च प्रवेशे निर्गमे तथा सङ्ग्रामे सर्वकार्येषु विघ्नस्तस्य न जायते। शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनौ ध्यायेत् सर्वविघ्नोपशान्तये। ॐ स्वस्ति श्रीकृष्णकृष्णाद्य भगवतो महापुरुषस्य वासुदेवस्य विष्णोराज्ञया प्रवर्तमानस्य अद्य ब्रह्मणः द्वितीयपरार्धे श्वेतवराहकल्पे वैवस्वतमन्वन्तरे कलियुगे प्रथमपादे जम्बूद्वीपे भारतवर्षे भरतखण्डे महामेरोर्दक्षिणे पार्श्वे गोदावर्याः गोकर्णमण्डले शालिवाहनशकवर्षे बौद्धावतारे अस्मिन् वर्तमानेन व्यावहारिके प्रभवारिषष्टिसंवत्सराणां मध्ये क्रोधिनामसंवत्सरस्य दक्षिणाजने वर्षऋतौ श्रावणमासे शुक्लपक्षे अद्य द्वादश्यायां तिथौ वासरस्तु भार्गववासरयुक्तायां शुभवार शुभयोग शुभकरण शुभतिथि शुभनक्षत्रयुक्तायाम् एवं गुणविशेषण विशिष्टायां शुभतिथौ मम उपात्त दुरितक्षयद्वारा श्री परमेश्वर प्रीत्यर्थम् अनादि अविद्यावासनया प्रवर्तमाने अस्मिन् वहति संसारचक्रे विचित्राभिः कर्मगतिभिः विचित्रासु अनेकासु पशुपक्षिमृगादियोनिषु पुनः पुनः अनेकथा जनित्वा केनापि पुण्यकर्म विशेषण इदानीन्तनमनुष्ये जन्म विशेषं प्राप्तवतोः अस्मिन् जिदने सेवाकर्तॄणां नामधेयस्य सत्यनारायणशर्मणः ज्येष्ठानक्षत्रे वृश्चिकराशोजातस्य राघवेन्द्रनामधेयस्य आश्लेषानक्षत्रे कर्काटकराशोजातस्य गणेशनामधेयस्य धनिष्ठानक्षत्रे कुम्भराशोजातस्य श्रीनिवास CPV नामधेयस्य उत्तराषाढानक्षत्रे जातस्य केशवराजनामधेयस्य अश्विनीनक्षत्रे जातस्य विकृतगौडनामधेयस्य बसप्पहोसमनिनामधेयस्य रोहिणीनक्षत्रे जातस्य मुरलीकरिष्मानाम्याः मघानक्षत्रे जातस्य विजयलक्ष्मीनाम्याः मृगशिरानक्षत्रे जातायाः चन्द्रकान्तकुलकर्णिनामधेयस्य पूर्वाफल्गुनीनक्षत्रे जातस्य लोचनानाम्याः लक्ष्मीनाम्याः धरणीनक्षत्रे जातायाः शेखरनामधेयस्य अश्विनीनक्षत्रे जातस्य रूपेश DR नामधेयस्य पूर्वाभाद्रानक्षत्रे जातस्य सदानन्दगौडपाटीलनामधेयस्य शतभिषानक्षत्रे जातस्य जयलक्ष्मी अंगडिनामधेयस्य श्रवणानक्षत्रे जातस्य अरुण गंजी नामधेयस्य उत्तानक्षत्रे जातस्य रुद्रेश अल्केरे नामधेयस्य पुनर्वसो नक्षत्रे जातस्य रूपासंगडी नामधेयस्य विशाखानक्षत्रे जातस्य कार्तिक नंदन नामधेयस्य पुनर्वसो नक्षत्रे जातस्य लक्ष्मी प्रसन्न खेरूर नामधेयस्य धरणीनक्षत्रे जातस्य राजू नामधेयस्य उत्तानक्षत्रे जातस्य सुनील कुमार नामधेयस्य अनुराधानक्षत्रे जातस्य गान्नवी उमेश अर्कसाली नामधेयस्य मूलानक्षत्रे जातस्य सिद्धलिंगेश्वर नामधेयस्य शतभिषानक्षत्रे जातस्य मनोहर नामधेयस्य पुष्यानक्षत्रे जातस्य गायत्री नाम्याः उत्तराफल्गुनीनक्षत्रे जातायाः शशिधर नामधेयस्य रेवतीनक्षत्रे जातस्य शैलानाम्याः अनुराधानक्षत्रे जातायाः श्रवणकुमार नामधेयस्य आर्द्रानक्षत्रे जातस्य श्रीनिवासरेड्डी नामधेयस्य उत्तानक्षत्रे जातस्य किरण तलवार नामधेयस्य मृगशिरानक्षत्रे जातस्य उषाराणी नाम्याः धनिष्ठानक्षत्रे जातायाः लतामणी नाम्याः शतभिषानक्षत्रे जातायाः लोकेश नामधेयस्य धरणीनक्षत्रे जातस्य आनन्दके नामधेयस्य मूलानक्षत्रे जातस्य मुनिराजु नामधेयस्य मूलानक्षत्रे जातस्य यशस्यल्लूर् नामधेयस्य अश्विनीनक्षत्रे जातस्य शिवशंकर रोहिणीनक्षत्रे वृषभराशोजातस्य
रम्या नाम्याः चित्तानक्षत्रे जातस्य अरुण देसाई नामधेयस्य अश्विनी नक्षत्रे जातस्य राजशेखर नामधेयस्य ज्येष्ठानक्षत्रे जातस्य जलपाड मडशिरेश नामधेयस्य इब्राहिमपुर नामधेयस्य स्वाति नक्षत्रे जातस्य वाणी प्रकाश नामधेयस्य रोहिणी नक्षत्रे जातस्य विजय कुमार नामधेयस्य रोहिणी नक्षत्रे जातस्य वसंत कुमार नामधेयस्य रोहिणी नक्षत्रे जातस्य वसंत कुमार नामधेयस्य रोहिणी नक्षत्रे जातस्य विनय हच्चन नामधेयस्य रेवती नक्षत्रे जातस्य जमुनानां याः रेवती नक्षत्रे जाता याः अण्णप्पज्जी नामधेयस्य ज्येष्ठा नक्षत्रे जातस्य शकुन्तला सतीश नामधेयस्य ज्येष्ठा नक्षत्रे जातस्य विजयलक्ष्मी बालराज नामधेयस्य पूर्वाषाढ़ा नक्षत्रे जातस्य राजेश नामधेयस्य मूला नक्षत्रे जातस्य मोहन कुमार नामधेयस्य उत्तराफल्गुनी नक्षत्रे जातस्य मल्लिकार्जुनय्य नामधेयस्य मृगशिरा नक्षत्रे जातस्य चंद्रशेखर नामधेयस्य उत्तराभाद्रा नक्षत्रे जातस्य शिवकुमार केएस नामधेयस्य श्रवणा नक्षत्रे जातस्य नव्या श्रीनाम्याः रेवती नक्षत्रे जातायाः दीपक नामधेयस्य कृतिका नक्षत्रे जातस्य चिदानंद नामधेयस्य उषा नक्षत्रे जातस्य चेतन कुमार वस्त्रद नामधेयस्य विशाखा नक्षत्रे जातस्य लीला नाम्याः धरणी नक्षत्रे जातायाः गुरुप्रसन्न कुमार नामधेयस्य धरणी नक्षत्रे जातस्य रविकुमार नामधेयस्य आश्लेषा नक्षत्रे जातस्य श्लोक नामधेयस्य श्रवणा नक्षत्रे जातस्य सोहन नामधेयस्य पूर्वाभाद्रा नक्षत्रे जातस्य सुनील कुमार नामधेयस्य अनुराधा नक्षत्रे वृश्चिकराशो जातस्य हुसैन खान नामधेयस्य हस्ता नक्षत्रे जातस्य प्रशांत पाटील नामधेयस्य मृगशिरा नक्षत्रे जातस्य किम्पी नाम्याः रोहिणी नक्षत्रे जातायाः नटराज नामधेयस्य मूला नक्षत्रे जातस्य आनंद नामधेयस्य कृतिका नक्षत्रे जातस्य मंगलम्मा नाम्याः यल्लप्प नामधेयस्य मघा नक्षत्रे जातस्य शिवकुमार नामधेयस्य दृष्टा नक्षत्रे जातस्य इंदुमती अन्वेकर नामधेयस्य अनुराधा नक्षत्रे जातस्य चेतना शैव नामधेयस्य अनिष्टा नक्षत्रे जातस्य बसवराज तेरदाळ नामधेयस्य मूला नक्षत्रे जातस्य श्रीनिवास नामधेयस्य उत्तराषाढ़ा नक्षत्रे जातस्य महादेवस्वामी नामधेयस्य मृगशिरा नक्षत्रे जातस्य नारायणस्वामी नामधेयस्य अनुराधा नक्षत्रे जातस्य गणेश मोहन गौड नामधेयस्य कनिष्ठा नक्षत्रे जातस्य चैत्रानां याः रेवती नक्षत्रे जातायाः मोहन नामधेयस्य पूर्वाफल्गुनी नक्षत्रे जातस्य नारायणस्वामी नामधेयस्य श्रवणा नक्षत्रे जातस्य सौम्यानां याः चित्ता नक्षत्रे जातायाः जगदेश नामधेयस्य पूर्वाषाढ़ा नक्षत्रे जातस्य चंद्रशेखर नामधेयस्य उत्तराभाद्रा नक्षत्रे जातस्य सूर्येन्द्र शेट्टी नामधेयस्य पूर्वाफल्गुनी नक्षत्रे जातस्य मंजुनाथ नामधेयस्य पूर्वाभाद्रा नक्षत्रे जातस्य मंजुनाथ रेड्डी नामधेयस्य मखा नक्षत्रे जातस्य शिवलिंगस्वामी नामधेयस्य मूला नक्षत्रे जातस्य नम्रतानां याः पूर्वाभाद्रा नक्षत्रे जातस्य सौभाग्यानां याः शतभिषा नक्षत्रे जातायाः लोकेश नामधेयस्य धरणी नक्षत्रे मेषराशो जातस्य नवीन नामधेयस्य मनोरसो नक्षत्रे जातस्य कल्मेश तलमायि नामधेयस्य श्रवणा नक्षत्रे जातस्य शिवनाथ मोहन उप्पार नामधेयस्य उत्तराभाद्रा नक्षत्रे जातस्य शिवराज नामधेयस्य मनोरसो नक्षत्रे जातस्य महेश गदग नामधेयस्य मृगशिरा नक्षत्रे जातस्य संजीव मालगी नामधेयस्य तुलाराशो जातस्य शांतराज नामधेयस्य पुच्छय्य नामधेयस्य मकरराशो जातस्य जीवन हिचके नामधेयस्य मकरराशो जातस्य सर्वेषां सह कुटुम्बस्य निरंजनी एम के नामधेयस्य अनुराधा नक्षत्रे जातस्य बालकृष्ण नामधेयस्य मूला नक्षत्रे जातस्य नागराज जेवी नामधेयस्य अनुराधा नक्षत्रे जातस्य उपेन्द्र नामधेयस्य आर्द्रा नक्षत्रे जातस्य पार्थसारथि नामधेयस्य उत्तराफल्गुनी नक्षत्रे जातस्य मनोहर नामधेयस्य मघा नक्षत्रे जातस्य मैलर राव नामधेयस्य मघा नक्षत्रे जातस्य सदानंद नामधेयस्य आर्द्रा नक्षत्रे जातस्य मनोहर कविता नाम्याः नामधेयस्य मघा नक्षत्रे जातस्य धरणीनां याः पूर्वाषाढ़ा नक्षत्रे जातस्य सहना अड्डप्प मंटूर नामधेयस्य वृषदा नक्षत्रे जातस्य दीपक कुमार आराध्य नामधेयस्य
रेवतीनक्षत्रेणादस्य महान्तेश कल्लप्प सुंकद्नामधेयस्य मघानक्षत्रेणादस्य राजु नामधेयस्य चित्तानक्षत्रेणादस्य शिवराजनामधेयस्य मृहिरानक्षत्रेणादस्य संतोष पूजारनामधेयस्य चित्तानक्षत्रेणादस्य रमेश नामधेयस्य चित्तानक्षत्रेणादस्य विश्वनाथ नामधेयस्य रोहिणीनक्षत्रेणादस्य सिद्धपचन्नापुरनामधेयस्य मृहिरा स्वातिनक्षत्रेणादस्य गीता नाम्न्याः धनिष्ठानक्षत्रेणादायाः प्रसाद राजसिंहनामधेयस्य हस्तानक्षत्रेणादस्य माधुरी नाम्न्याः अनुराधानक्षत्रेणादस्य कन्दस्वामिनामधेयस्य विशाखानक्षत्रेणादस्य वीरेन्द्रस्वामीजीनामधेयस्य पुष्यानक्षत्रेणादस्य सविता नाम्न्याः सवितानक्षत्रेणादस्य जगदीशनामधेयस्य उत्तराषाढानक्षत्रेणादस्य बालकृष्णनामधेयस्य मूलानक्षत्रेणादस्य प्रसादनामधेयस्य अनुराधानक्षत्रेणादस्य सिद्धारूढ कटगिहल्ली मठनामधेयस्य पूर्वाभाद्रानक्षत्रेणादस्य जजा अंगडिनामधेयस्य उत्तराषाढानक्षत्रेणादस्य महादेवम् मघानक्षत्रेणादस्य श्रीधर भरणी नक्षत्रेणादस्य मंजुनाथ मघानक्षत्रेणादस्य मुनिराजनामधेयस्य पुनानक्षत्रेणादस्य कमलेश्वर उत्तराभृगुणी नक्षत्रेणादस्य सुब्रह्मण्यनामधेयस्य उत्तराभाद्रानक्षत्रेणादस्य गीता शेषनामधेयस्य उत्तराभाद्रानक्षत्रेणादस्य राधानाम्न्याः चित्तानक्षत्रेणादायाः राजेश सोमन कर्नामधेयस्य स्थानक्षत्रेणादस्य मंजुनाथनामधेयस्य वृषरानक्षत्रेणादस्य अनिलकुमारनामधेयस्य कृत्तिकानक्षत्रेणादस्य दीपकुमारनामधेयस्य पूर्वाभाद्रानक्षत्रेणादस्य वीरय्यनामधेयस्य भरणीनक्षत्रेणादस्य लिखिता नन्दप्पनामधेयस्य भरणीनक्षत्रेणादस्य सर्वेषां सह कुटुम्बानां क्षेमस्थैर्यवीर्य अभय आयुरारोग्य ऐश्वर्याभिवृद्ध्यर्थं धर्मार्थकाममोक्षाख्य चतुर्विधफलपुरुषार्थसिद्ध्यर्थं समस्तविधसौभाग्यप्राप्त्यर्थं विशेषतः सर्वेषाम् आस्तिकभक्तमहाजनानां सपुत्रः पुत्रिकयोः सभ्रातृकयोः साश्रितबन्धुजनवर्गयोश्च जन्माभ्यासात् जन्मप्रभृति एतत्क्षणपर्यन्तं बाल्ये वयसि कौमारे यौवने वार्धकेषु च जाग्रत्स्वप्नसुप्त्यवस्थासु मनोवाक्काय कर्मेन्द्रिय ज्ञानेन्द्रियव्यापारैः कामक्रोधलोभमोहमदमात्सर्यादिभिः सम्भावितानाम् अस्मिन् जन्मनि पूर्वजन्मनि जन्मजन्मान्तरेषु च ब्रह्महत्यासुनापानस्वर्णस्तेज गुरुतल्पगमन उद्भूतानां समरूपपातकानां निक्षिप्तायाः शरणागतायाः प्रव्राजितायाः संसर्गनिमित्तानाम् असत्प्रतिग्रह वृक्षच्छेदधान्यरौप्यपरस्तेज शूद्रप्रेष्यत्व अन्धहीनसख्यसुतत्यागदारविक्रय मातृद्रोह पितृद्रोह गुरुद्रोह स्वामिद्रोह कृतघ्नत्व निष्ठुरभाषणक्षेत्रहरणादि आतताजित्तदोषपरिहारार्थं दत्तापहरण प्रेष्यत्वविघातन परवञ्चन परनिन्दन परधन परदारापहरण मांसादि निषिद्धभक्षनिमित्तानां गार्हस्थ्य पञ्चमहायज्ञादि अकरणनिमित्तानां महापातकानाम् अतिपातकानाम् उपपातकानां संकलीकरणानां मलिनीकरणानाम् अपात्रीकरणानां जातिभ्रंशकरणानां प्रकीर्णकानां जागृतः सकृत्कृतानाम् अज्ञानतश्च अभ्यस्तानां निरन्तराभ्यस्तानां चिरकालाभ्यस्तानाम् एवं नवानां नवविधानां बहूनां बहुविधानां सर्वेषां पापानाम् अपनोदनार्थं महादेवादीनां प्रसादसिद्ध्यर्थम् आदित्यात्मक श्रीरुद्रप्रसादसिद्ध्यर्थं शरीरे वर्तमानवर्तिष्यमाण समस्तरोगपीडपरिहारद्वारा क्षिप्र आरोग्यसिद्ध्यर्थम् आध्यात्मिक आदिदैविक आदिभौतिक नवजनित तापत्रयनिवृत्त्यर्थं गृहे वसतां द्विपदां चतुष्पदां च नीरोग्यशदाजुषसिद्ध्यर्थं पुत्र पौत्र धनधान्य तेजो लक्ष्म्यादि सकल संपत्स्वर्ध्यर्थं श्री बसवेश्वर क्षेत्रे सान्निध्याभिवृद्धिपूर्वक नित्योत्सव पक्षोत्सव मासोत्सव संवत्सरोत्सवादीनां दिने दिने अभिवृद्ध्यर्थं श्री बसवेश्वर क्षेत्रे संकल्पित जीर्णोद्धारकार्यः निर्विघ्नेन परिसमाप्त्यर्थं श्री बसवेश्वरस्य पूर्ण अनुग्रह प्रदानसिद्ध्यर्थं श्री परमेश्वर प्रीत्यर्थम् अतिरुद्र महाजाग महाप्रायश्चित्त मंगल शिवाराधनं कर्म करिष्ये। ओम नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यंबकाय त्रिपुरान्तकाय त्रिगाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय सर्वेश्वराय सदाशिवाय शंकराय मृत्युंजयाय श्रीमन्महादेवाय नमः। ओम इडादेवहोर्मनुर्यज्जनेर्बृहस्पतिरुक्था मदानिशगुंसि षद्विश्वे देवासूक्तमाचः पृथिवीमा धर्मामाहिकं श्रीर्मधुमनिष्ये मधुजनिष्ये मधुभक्ष्यामि
మధువదిష్యామి మధుమతీం దేవేభ్యో వాచబుద్ధ్యాసకం శుశ్రూషేణ్యాం మనుష్యేభ్యస్తం మా దేవా అవంతు శోభాజీ పితరోను వదంతు. ఓం శాంతి శాంతి శాంతి. హరి ఓం.